अथैष सल्लोकदया सुधार्द्रया सदा गमस्तेन निरासकामया रमावरावास भुवा विशारदो विशालया चिन्तयदात्मनो धिया अनन्यसंगाद् गुणसंगिता हरेः जनस्यमानं तु विशिष्टचेष्टितम् असंगमस्मात् प्रकटीकरोम्यहं निजं भजन् पारमहंस्यमाश्रमम् मम प्रभोर्नापरथा हि शोभते द्विषस्सु विष्णुं यददण्डधारणं हरिस्वसानन्वचिरादसद्भिदे भवेदतो नास्मि च दण्डधारकः विचिन्तयन्नित्थमनन्तचिन्तकः समस्तसन्न्यासनिबद्धनिश्चयः असावनुज्ञार्थमथानमद्धरिं समस्तसंव्यापिनमात्मदायगम् निजे जने किं नमसीति पृच्छति ब्रुवन् स्ववस्तु प्रणतिं व्यधामिति गुरोः किलान्वेषणवान् जगद्गुरुः तदा जगामाखिललोकशिक्षकः यतिर्यतात्मा भुवि कश्चनाभवत् विभूषणो भूरि विरक्तिभूषणः न नाम मात्राच्छुचिमर्थतोऽपियं जनोच्युत प्रेक्षमुदाहरस्फुटम् पुरैष कृष्णाकरसिद्धशुद्धिमद्वरान्न भुक्त्या किल पाण्डवालये विशोधितात्मा मधुकृत्प्रवृत्तिमान् चचारकांश्चित् परिवत्सरान्मुदा अभूत्कुशास्त्राभ्यसनं न पातकं क्रमागताद्विप्रतिसारतो यतेः यथा कुशस्त्राध्यसनं मुरद्विषः पदाम्बुजे व्याधवरस्य गर्हितम् विनीतमाम्नाय शिरो विशारदं सदैव तत्त्वं प्रबुभुत्सुमादरात् गुरुर्विदित्वोपनतां निजामृतिं कदाचिदूचेतमुपह्वरे गिरम् अहं स्वयं ब्रह्मन किञ्चिदस्ति मत्परं विजृम्भेत यदा स्फुटं चितिः इतीह माया समयोपपादितं निरन्वयात् सुव्रतमास्म विश्वसीः यदेतदात्मैक्यमुपास्ति चोदितं न मे गुरोरप्यपरोक्षतां गतं पुरातनानामपि सौम्य कुत्रचित् ततो मुकुन्दं भज संविदे मुदा इतीदमादिश्यवचो वचस्विनि स्वके गुरौ लोकमथान्यमीयुषि असेवतालोच्य मुहुर्गुरोर्गिरं सरूप्यपीठालयमिन्दिरावरम् सुभक्तिना तेन स भक्तवत्सलो निषेवितस्तत्र परं बुभुत्सुना भविष्यतः शिष्यवराद्धि विद्धि माम् इति प्रविष्टः पुरुषं तमभ्यधात् प्रतीक्षमाणं तमनुग्रहं मुदा निषेवमाणं पुनरम्बुजे क्षणं सतां गुरुः कारणमानुषाकृतिः यतिं प्रशान्तं तमुपाससादसः सुतं यतीन्द्रानुचरं विरागिणं निशम्य सन्न्यासनिषण्णमानसं सुवत्सलौ रूप्यतळालयस्थितं वियोगतान्तौ पितरौ समीयतुः वराश्रमस्ते जरतोरनाथयोः न जीवतो स्यादयिनन्दनावयोः सयाचनं वाक्यमुदीर्यताविदं परीत्यपुत्राय नतिं वितेनतुः नतिर्न शुश्रूषु जनाय शस्यते न तं भवद्भ्यां स्फुटमत्र साम्प्रतम् अहो विधात्रा स्वयमेव दापिता तदभ्यनुज्ञेति जगाद स प्रभुः अनुत्तरज्ञः सतमर्थयन् पुनः यतीन्द्रमानम्यगतः प्रियायुतः गृहे वसन् कल्पसमान् क्षणान्नयन् सुताननेन्दोरनिशं ततो स्मरत् सचिन्तयन् पुत्रमनोरथं शुच पुनश्च तीर्त्वोपगतो महानदीं यतीश्वरानुव्रतमात्मनन्दनं तमैक्षतग्रामवरे मठान्तरे सजातकोपाकुलितोधरासुरो महात्मनां लङ्घनभीरुरप्यलं सुतस्य कौपीन धृतौ हि साहसप्रतिश्रवो मे दृढ इत्यभाषत क्षणेन कौपीन धरो निजं पटं विदार्य हेतात कुरुष्व साहसम् इतीममुक्त्वा प्रभुरब्रवीत् पुनः शुभान्तरायं न भवांश्चरेदिति
न पुत्र पित्रो रवनं विना शुभं वदन्ति संतो ननु तौ सुतौ मृतौ निवर्तमाने नहि पालकोऽस्ति नौ त्वयीति वक्तारमिमं सुतो ब्रवीत् यदा विरक्तः पुरुषः प्रजायते तदैव संन्यासविधिश्रुतौ श्रुतः न संगहीनोऽपि परिव्रजामि वाम् अहं तु शुश्रूषुमकल्पयन्निति बहुश्रुतत्वाद्यदि तत्सहे बलात् न सा सवित्री विरहं सहेतते इति द्विजेनाभिहितेन मत्सतं भवाननुज्ञां प्रददात्विति ब्रुवन् विचिन्त्य विद्वान् स निरुत्तरीकृतः तथास्तु मातानुवदेद्यदीति तम् उदीर्य कृच्छ्रादुपगम्य मन्दिरं प्रिया सकाशे तमुदन्तमब्रवीत् निशाचरारेरिव लक्ष्मणः पुरा रुकोदरस्येव सुरेन्द्रनन्दनः गदोऽथ शौरेरिव कर्म कृत्प्रियः सुभक्तिमान् विश्वविदोऽनुजो भवत् कदाचिदाप्यालय बुद्धिरालयं निवेदयन् पालकमेतमेतयोः दृढस्वसन्न्यासनिषेधनिश्चयां धवानुमत्येदमुवाच मातरम् वराश्रमाप्तिं मम संवदस्व मां कदाचिदप्यम्ब यदीच्छसीक्षितुं यदन्यथा देशमिमं परित्यजन् न जातु दृष्टेर्विषयो भवामि वः इति ब्रुवाणे तनये कदाचिदप्यदर्शनं तस्य मृतेर्निदर्शनं विचिन्त्य पर्याकुलिता चिकीर्षितं सुतस्य कृच्छ्रान्यरुणन्न सा शुभा अथोपगम्यैष गुरुं जगद्गुरुः प्रसाद्यतं देववरप्रसादितः सदा समस्ताश्रमभाक् सुरेश्वरो विशेषतः खल्वभजद्वराश्रमम् क्रियाकलापं सकलं सकालवित् विधानमार्गेण विधाय केवलं सदा प्रसन्नस्य हरेः प्रसत्तये मुहुः समस्तन्यसनं समभ्यधात् अनन्तमात्रान्तमुदाहरन्ति यं त्रिमात्रपूर्वं प्रणवोच्चयं बुधाः तदा भवद्भावि चतुर्मुखाकृतिः जपाधिकारी यतिरस्य सूचितः गुणानुरूपोन्नतिपूर्णबोधयित्यमुष्य नाम द्विजवृन्दवन्दितः उदाहरद्भूरियशा हि केवलं न मन्त्रवर्णः स च मन्त्रवर्णकः निरङ्गरागं मुखरागवर्जितं विभूषणं विष्टपभूषणायितम् अमुं धृताषाढमवेक्ष्य मेनिरे स्वभावशोभानुपमेति जन्तवः भुजङ्गभूतेश विहङ्गपादिकैः प्रवन्दितः सावसरः प्रतीक्षणैः न नाम सोऽयं गुरुपूर्वकान्यतीन् अहो महीयो महतां विडम्बनम् वराश्रमाचारविशेषशिक्षणं विधिः सुरस्याचरितं निशामयन् विशेषशिक्षां स्वयमाप्य धीरधीः यतीश्वरो विस्मयमायतान्तरम् सरूप्यपीठालयवासिने यदा न नामनाथाय महामतिर्मुदा तदा मुनाग्राहि नरप्रवेशिना भुजे भुजेनाशु भुजङ्गशायिना चिरात्सुतत्वं प्रबुभुत्सुना त्वया निषेवणं मे यदकारि तत्फलम् इमं ददामीत्यभिधाय सोमुना तदा प्रणीय प्रददेच्युतात्मने अनुग्रहं तं प्रतिगृह्य साग्रहं मुदात्मनाप्तां कृतकृत्यतां स्मरन् अभूदसङ्गोऽपि ससत्सुसङ्गवान् असङ्गभूषाननु साधुसङ्गिता इया सति स्वस्तटिनीं मुहुर्मुहुः नमत्यनुज्ञार्थिनि भूरि चेतसि तमस्मरत्स्वामिनमेव दूनधीः गुरुर्भविष्यद्विरहाग्निशङ्कया इतस्तृतीये दिवसे द्युनिम्रगा त्वदर्थमास्माकतटाकमाव्रजेत् अतो न याया इति तं तदावदत् प्रविश्य कञ्चित् करुणाकरो हरिः तदा ज्ञयोपागतजाह्नवीजले जनोऽत्र सस्नौ सह पूर्णबुद्धिना ततः परं द्वादशवत्सरान्तरे सदा व्रजेत्सा तदनुग्रहाङ्किनी
गते दिनानां दशके समासके वराश्रमं प्राप्य सपत्रलम्बनं जिगाय जैत्रान् बहुतर्ककर्कशान् सवासुदेवाह्वय पण्डितादिकान् गुरोस्वशिष्यं चतुरं चिकीर्षतः प्रचोदनाच्छ्रोतुमिहोपचक्रमे अथेष्टसिद्धिश्चलजाति वारिधिः निरादरेणापि महात्मनामुना तदाद्यपद्यस्थमवद्यमण्डलं यदावदत् षोडशकद्वयात्मकम् उपर्यपास्तं तदिति ब्रुवत्यसौ गुरौ तमूचे प्रणिगद्यतामिति भवत्प्रवक्तृत्वसमर्थता न मे सकोपमित्थं वदति व्रतीश्वरे अपीहमायासमये पटौ नृणां बभूव तद्दूषणसंशयाङ्कुरः बुधोभिधानं श्रवणं बुधेतरो ध्रुवं विदध्याद् विमुमुक्षुरात्मनः यतिर्विशेषादिति लोकचोदनात् प्रवक्तिमायासमयं स्म पूर्णधीः अखण्डितोपन्यसनं विसंशयं ससम्प्रदायं प्रवचो दृढोत्तरं समागमन् श्रोतुममुष्य साग्रहाः जनाश्रुताढ्याश्चतुरा बुभूषवः कुरोरुपान्ते श्रवणे रतेर्द्विजैः सपञ्चशैर्भागवते कदाचन बहुप्रकारे लिखिते पिवाचिते प्रकारमेकं प्रभुरभ्यधादृढम् परप्रकारेष्वपि सम्भवस्सुते विनिर्णयोऽस्मिन् कथमित्युदीरिते मुकुन्दबोधेन महाहृदब्रवीत् प्रकारमेनं भगवत्कृतं स्फुटम् निगद्यतां गद्यमिहैव पञ्चमे जगद्गुरोर्वेत्थकृतिस्थितिं यदि इति ब्रुवाणे यति सत्तमे स्वयं तदुक्तमार्गेण जगादभूरिहृत् अशेषशिष्यैश्च तदाज्ञया तदा परीक्षणायैक्षि समस्तपुस्तकं स तत्र हन्तैकतमे स्थितं त्यजन् न तावदध्यायनिकायमभ्यधात् अत्र जन्मनि न यत्पठितं ते जैत्रभाति कथमित्यमुनोक्ते पूर्वजन्मसु हि वेदपुरेदं सर्वमित्यमितबुद्धिरुवाच इति बहुविधविश्वाश्चर्यचित्तप्रवृत्तेः जगति विततिमापन्नूतनाप्यस्य कीर्तिः क्षपिततततमस्काभास्करीव प्रभालं सुजनकुमुदवृन्दानन्ददाचन्द्रिकेव इति श्रीमत्कविकुलतिलकत्रिविक्रमपण्डिताचार्यसुत श्रीनारायणपण्डिताचार्यविरचिते श्रीमध्वविजये आनन्दाङ्किते चतुर्थः सर्गः।